स्वागतम सुस्वागतम। श्रीशैल श्रृंगे विविध प्रसंगे शेषाद्रि श्रृंगेपि सदा वसंतम तमर्जुनम मल्लिक पूर्वमेनम नमामि संसार समुद्र सेतुम। श्रीशैल क्षेत्रम शैव क्षेत्रालो तलमानिकमैंदि। ज्योतिर्लिंग शक्तिपीठालु ओके गिरिश्रृंगंपै वेलसिन पुण्यक्षेत्रमैन श्रीशैलम सकल लोकाराध्यंगा भासिल्लुतोंदि। అటువంటి దివ్య క్షేత్రం నుంచి ఆది దంపతులు దిగి వచ్చిన వేళ నేడు ఇదే వేదికపై ఉజ్జయిని నుంచి విచ్చేసిన అర్చకుల ఆధ్వర్యంలో మహాకాళేశ్వర జ్యోతిర్లింగానికి అద్భుత రీతిలో భస్మార్చన కూడా జరగనుంది. పున్నమి వెలుగుల్లో భస్మార్చన దర్శనానికి మించిన మహద్భాగ్యం మరొకటి ఉండదు. అంతేకాదు, నేడు భక్తులను అనుగ్రహించేందుకు మైసూర్ అవధూత దత్తపీఠం పీఠాధీశ్వరులు శ్రీ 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 గణపతి సచ్చిదానంద స్వామివారు వేయించేయనున్నారు. అలాగే కార్తీక వైభవం గురించి ప్రముఖ ఆధ్యాత్మికవేత్త బంగారయ్య శర్మ గారి ప్రవచనం కూడా ఉంటుంది. ఇంతటి విశిష్ట కార్యక్రమాన్ని వేదపఠనంతో ప్రారంభించవలసిందిగా శ్రీ శారదా వైదిక స్మార్త వేద పాఠశాల వేద విద్యార్థులను కోరుతున్నాం. వేదపఠనం. कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आन शृण्वन्नोतिभिस्वीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवतो गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः श्रीमहागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रान्विता या वीणावररन्दमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यावः विश्वम्भरीं विशालाक्षीं वर्कल्गिरिनिवासिनीं विद्या सरस्वतीं वन्दे वीणापुस्तकधारिणीम् आशुशिशानो वृषभोण युद्धो घना घनः शोभनश्चर्षणीनाम् सङ्क्रन्दनो निमिष एकवीरशतपुंसेना अजयत् साकमिन्द्रः सङ्क्रन्दनेना निमिषेण जिष्णुना युत्कारेण दुष्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सहध्वयुधो नरयिषु हस्तेन वृष्णा सैषु हस्तैः स्वनिषङ्गिभिर्वशी सग्स्रष्टा सयुध इन्द्रो गणेन सगुंसृष्टजित्सोमपाबाहुषध्योध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीया रथेन रक्षोहा मित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रवृणो युधा जयन्नस्माकमेद्यविधा रथाना गोत्रभिदं गोविदं वज्रबाहुं जयन्तमज्म प्रवृणन्तमोजसा इमगुंसजाता अनुवीरयध्वमिन्द्रगुंसखायोऽनुसगुरभध्वम् बलविज्ञायस्थवीरः प्रवीरः सहस्वाणाजी सहमान उग्रः अभिवीरो अभिनत्वा दहोजा जैत्रमिन्द्ररथमातिष्ठ गोविदो
अभिगोत्राणि सहसा गाहमानो दायो वीरशतमन्युरिन्द्रः दुष्यवनप्रुतनाशाढयुध्योऽस्माकपुंसेनावतु प्रयुत्सु इन्द्रासान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्द्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुंशर्धमुग्रम् महामनसां भुवनच्यवानां घोषो देवानां जयतामुदस्थात् अस्माकमिन्द्रः समृतेषु ध्वलेष्वस्माकैयाशवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवामदाहवेषु उद्धर्षय मघवन्नायुधान्युत्सत्वनां मामकानां महागुंसि उद्वृत्रहन्वादिनां वादिनान्युद्रथानां जयतामेतु घोषः उपप्रेत जयता नरस्थिरावस्सन्तु बाहवः इन्द्रो वश्यर्म यच्छत्वना धृष्या यथा सथा अवसृष्टा परापदशरव्ये ब्रह्मसघोषिता गच्छा मित्रान् प्रविशमैषान् कञ्चनोत्थितः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजावृतेनाभिवस्ता उरोर्वरीयो वरिहस्ते अस्तु जयन्तं द्वामनुमदन्तु देवाः यत्र बाणाः सम्बदन्ति कुमाराभिशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्व यच्छतु ममाग्नेवच्चो विहवेष्वस्तु वयं द्वेन्धानास्तनुबम्बुषेव मह्यन्नवन्दा प्रतिशश्चरस्रस्त्वयाध्यक्षेण वृतणा जयेम मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमुरुगोपमस्तु मह्यं वादः पवता मे अस्मिन् मयि देवाद्रविणमायजन्तः मय्याशीरस्तु मयि देवहूतिः दैव्याहोता रावनिषन्त पूर्वेरिष्टास्यावतनुवा सुवीराः मह्यै यजन्तु मम यानि हव्यानूतिः सत्या मनसो मे अस्तु येनो मालिकाङ्गतवच्चनाहं विश्वे देवासो अधिवोचता मे देवीषडुर्वीरुणः कृणोत विश्वे देवास इह वीरयध्वम् माहास्महि प्रजया मातनोभिर्मारधामद्विषते सोमराजन् अग्निर्मन्यं प्रतिनुदन् पुरस्तादलब्धो गोपाः परिपाहिनस्त्वम् प्रत्यञ्चोयन्तु निगुतः पुनस्ते मैषाचित्तं प्रबुधा विनेशत् धाता धातृणा भुवनस्य यस्पतिर्देवगोसवितारमभिमातिशाहम् इमै यज्ञमश्विनो भा बृहस्पतिर्देवायजमानन्यर्थात् पुरुव्यजानो महिषः शर्म यगोदरस्मिन् हवे पुरुहोदः पुरुक्षो स नः प्रजाले हर्यश्व मृणयेन्द्रमानोरीरिशो मा परादा येन
सपत्नापते भवन्द्रिन्द्राग्निभ्यामवबाधामहेतान् वसवो रुद्रादित्या उपरि स्पृशं मोग्रञ्जेत्तारमधिराजमक्रन् अर्वाञ्चमिन्द्रममुदो हवामहेयो गोजिद्धनदिदश्वजिद्यः इमन्नो यज्ञं विहवे जुषस्वास्य कुर्मो हरिवो मेदिनं त्वा अगणित फणि फण मणि गण किरणैररुणित निज तनु रवि तट वदन तट तट लुट धरि कुल कल विनलो गणपति अभिमित मेह दिशु दितुनालम्बोधर वर कुञ्जावस्थित कुङ्कुम वर्णधरम् शृङ्गश्वेदं प्रीत सुहस्तं प्रीतित सफल फलम् नागत्रय युग नाग विभूषण नाना गणपतितं तत्तन्नाना गणपतितं ललितं हृदयं वचनं मधुरं नयनैयुगलं करुणाभिमयम् मृदुलौ सुभगौ नव पद्मनिभौ परिदर्शय मे तव सच्चरणौ विद्या सरस्वती मातुः विजयोस्तु धर्मस्य विजयोस्तु अधर्मस्य नाशोस्तु प्राणिषु सद्भावनास्तु विश्वस्य कल्याणमस्तु संस्कृतस्य अभिवृद्धिरस्तु लोकाः समस्ता सुखिनो भवन्तु सर्वे जनाः सुखिनो भवन्तु गोहत्या निवारणास्तु मातुः विजयोस्तु भारतमातुः विजयोस्तु सनातन वैदिक धर्म की जय भोलाशंकर भगवान की जय ओम शांति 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 पुन्नमी వెలుగులతో ప్రభవిస్తున్న ఈ కైలాస ప్రాంగణాన్ని వేద మంత్రాలతో ప్రతిధ్వనింప చేసినటువంటి వర్గం నుంచి విచ్చేశారు శ్రీ శారదా వైదిక స్మార్త వేద పాఠశాల వేద విద్యార్థులకు మీ అందరి తరపున ధన్యవాదాలు తెలియజేసుకుంటున్నాం. కార్తీక పూర్ణిమ ప్రదోషకాల వేళ.